अस्य श्रीललिताकवचस्तवरत्नमन्त्रस्य आनन्दभैरवऋषिः अमृतविराट्छन्दः श्रीमहात्रिपुरसुन्दरी ललितापराम्बा देवता। ऐं बीजं ह्रीं शक्तिः श्रीं कीलकं मम श्रीललिताम्बा प्रसादसिद्धध्ये श्रीललिताकवचस्तवरत्नमन्त्रजपे विनियोगः। ऐं अंगुष्ठाभ्यां नमः, ह्रीं तर्जनीभ्यां नमः, श्रीं मध्यमाभ्यां नमः, श्रीं अनामिकाभ्यां नमः, ह्रीं कनिष्ठकाभ्यां नमः। ऐं करतलकरपृष्ठाभ्यां नमः। ऐं हृदयाय नमः, ह्रीं शिरसे स्वाहा, श्रीं शिखायै वषट्, श्रीं कवचाय हुं, ह्रीं नेत्रत्राय औषट्, ऐं अस्राय फट् भूर्भुवस्वरोमिति दिग्बन्धः। ध्यानं श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थितां वागीशादिसमस्तभूतजननीं मञ्चे शिवाकारके कामाक्षीं करुणारसार्णवमयीं कामेश्वराङ्कसितां कान्तां चिन्मयकामकोटिनिलयां श्रीब्रह्मविद्यां भजे। पञ्चपूजां कृत्वा योनिमुद्रां प्रदर्श्य ककारः पातु शीर्षं मे, एकारः पातु फालकम्, ईकारः चुक्षिषि पातु श्रोत्रे रक्षल्लकारकः, ह्रींकारः पातु नासाग्रं वक्त्रं वाग्भवसञ्चिकः, हकारः पातु कंठं मे, सकारः स्कन्धदेशकम्, ककारो हृदयं पातु, हकारो जठरं तदा।